गणपति भवामहे कविम् कवेना उपवस्त्रमस्तम् ब्रह्मणाम् ब्रह्मणस्पदा न शृण्वन्धो श्रीविघ्नेश्वराय नमः एतस्य राज्यमादत्ते यो राजा हवेगुंसि भवन्ति एतां नो देवानागुं सवाः एवास्मै समान् प्रयच्छन्ते पुरस्ते राज्याय देवसो राजा भवति भवद्वै मष्टायै मक्वजाविवायै बहु माष जलायैरणायै महमस्तिक त्यै मुष्टिमत्ये भोराज सोषायै राजास्तु मेधा देवी जुषमाण्डा दुष्काजे भद्रासुमनस्य माना भ्रा दुष्कादुतमाना दुर्ता

सा मेधा सुलशता दवा मेथा सुलभिष्टो्यवर्णाशते जमस्वते पय सा बिंदवा मेहता सुप्रे का जुशमदा मेहधा मजि प्रजा मयि ज तेजोथा तो मज मेध मजि प्रजान मजेद्र इंद्रिजा मेधान मजि प्रजानि सौ तथा तो राजा प्रसख्य साहिनेमोभ मये भराय ब्रमह शे काम कां कायी तथा तो उपेंद्र राजमेश्वर महाराजा जय नमः पय्या अद्य अनन्तराजाय जसवस्तवादि राष्ट्र उत्तम महभवते सर्वस्य आप्ते सर्वस्य जिते सर्वदेवतेदा अप्राति सर्वंजयते जो मेदा दुस्वद प्रोष्टो देदानतेज प्रतिष्ठितः महेश्वर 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 महेश्वर

समुचितमिदम् नोतः शिवे पुरोत्रोदायतक्षिदपि कुमारा न भवति जगम् मातम् मातस्तव चरणसेवा न रचिता वा दत्तम् देवित्रविणमपि भूयस्तव मया कृत्वम् स्नेहम् मयि निरुपमम् यत्र पुरुषे क्वचिदपि पुमाता न भवति भविष्यक्त्वा देवा विथ विथ सेवा कुलतया पञ्चाशीते अर्जितमपि नीते तु भजसि विपाणी चेन्मातस्त भजसि कृपादापि भविता निरालम्बलम्बरजननितम् जाभिसरणम्

किं रोषदिन्दनपरेण कृतम् भजोभिः शामे त्वमेव यदि किञ्जनमयि अनाथे नमस्य कृपामुचितमम् वपरम् सवैव आपत्स्व मध्यस्मरणम् त्वदीयम् करोमि दुर्गे करुणाङ्गवेशि